भगवत गीता 12th चैप्टर श्लोका नंबर 14। संतुष्टः सततम् योगी, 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 यतात्मा दृढनिश्चयः, यतात्मा दृढनिश्चयः, यतात्मा दृढनिश्चयः, यतात्मा दृढनिश्चयः, यतात्मा दृढनिश्चयः, यतात्मा दृढनिश्चयः, मय्यर्पितमनोबुद्धिर्, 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 यो मद्भक्तः स मे प्रियः, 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 यो मद्भक्तः स मे प्रियः। फुल् श्लोक। सन्तुष्टः सततं योगी, यतात्मा दृढनिश्चयः, मय्यर्पितमनोबुद्धिर्, यो मद्भक्तः स मे प्रियः। Translation: One who is always satisfied, self-controlled, and engaged in devotional service with determination, his mind and intelligence fixed on me, such a devotee of mine is very dear to me. Thank you. Hare Krishna.